श्रीवाणी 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 वाक् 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 मृडान्यः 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 विदधति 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 भजनं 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 शक्तयः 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 यस्य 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 दिक्षु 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 प्राह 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 व्यूहं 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 यत् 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 आद्यं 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 प्रथमं प्रथमं प्रथमम् अपि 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 गुणं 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 भारती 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 पाञ्चरात्री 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 घोरां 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 शान्तां च शान्तां च शान्तां च मूर्तिं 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 प्रथयति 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 पुरुषः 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 प्राक्तनः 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 प्रार्थनाभिः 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 भक्तानां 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 यस्य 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 मध्ये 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 दिशतु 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 तत् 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 अनघाम् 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 अक्षम् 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 अध्यक्षताम् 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 वः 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 श्रीवाणी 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 वाङ्मृडान्यो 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 विदधति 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 भजनं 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 शक्तयो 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 यस्य दिक्षु यस्य दिक्षु यस्य दिक्षु प्राह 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 व्यूहं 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 यदाद्यं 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 प्रथमपि गुणं प्रथमपि गुणं प्रथमपि गुणं भारती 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 पाञ्चरात्री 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 घोरां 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 शान्ताञ्च मूर्तिं शान्ताञ्च मूर्तिं शान्ताञ्च मूर्तिं प्रथयति पुरुषः प्रथयति पुरुषः प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः प्राक्तनः प्रार्थनाभिः प्राक्तनः प्रार्थनाभिः भक्तानां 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 यस्य मध्ये यस्य मध्ये यस्य मध्ये दिशतु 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 तदनघां तदनघां तदनघाम् अक्षम् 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 तदनघामक्षम् तदनघामक्ष्यम् तदनघामक्ष्यम् अध्यक्षताम् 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 तदनघामक्षमध्यक्षताम् तदनघामक्षमध्यक्षताम्
तदनघामक्षमध्यक्षताम् वः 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 तदनघामक्षमध्यक्षतां वः तदनघामक्षमध्यक्षतां वः तदनघामक्षमध्यक्षतां वः श्रीवाणी वाङ्मृडान्यो विदधति भजनं शक्तयो यस्य दिक्षु श्रीवाणी वाङ्मृडान्यो विदधति भजनं शक्तयो यस्य दिक्षु श्रीवाणी वाङ्मृडान्यो विदधति भजनं शक्तयो यस्य दिक्षु प्राहव्यूहं यदाद्यं प्रथममपि गुणं भारती पाञ्चरात्रि प्राहव्यूहं यदाद्यं प्रथममपि गुणं भारती पाञ्चरात्री प्राहव्यूहं यदाद्यं प्रथममपि गुणं भारती पाञ्चरात्री घोरां शान्ता च मूर्तिं प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः घोरां शान्तां च मूर्तिं प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः घोरां शान्तां च मूर्तिं प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः भक्तानां यस्य मध्ये दिशतु तदनघामक्षमध्यक्षतां वः भक्तानां यस्य मध्ये दिशतु तदनघामक्षमध्यक्षतां वः भक्तानां यस्य मध्ये दिशतु तदनघामक्षमध्यक्षतां वः श्रीवाणी वाग्मृडान्यो विदधति भजनं शक्तयो यस्य दिक्षु प्राहव्यूहं यदाद्यं प्रथममपि गुणं भारती पाञ्चरात्रि घोरां शान्तां च मूर्तिं प्रथयति पुरुषः प्राक्तनः प्रार्थनाभिः भक्तानां यस्य मध्ये दिशतु तदनघामक्षमध्यक्षतां वः।